अनेकानि रोगान् सततानुशक्तान् अशेषकाय प्रसृतान् शेषान् औत्सुक्यमोहादतिदाय जघान यो पूर्ववैद्याय नमोऽस्तु तस्मै। अष्टाङ्गहृदयं निदानस्थानं प्रथमोऽध्यायः। अथातः सर्वरोगनिदानं व्याख्यास्यामः। इतिहस्माहुरात्रेयादयो महर्षयः। रोगः पाप्मा ज्वरो व्याधिर्विकारो दुःखमामयः यक्ष्मातङ्कगदाबाधः शब्दः पर्यायवाचिनः। निदानं पूर्वरूपाणि रूपाण्युपशयस्तथा सम्प्राप्तिश्चेति विज्ञानं रोगाणां पञ्चधा स्मृतम् निमित्तहेत्वायतन प्रत्ययोत्थानकारणैः निदानमाहुः पर्यायैः प्राग्रूपं येन लक्ष्यते उत्पित्सुरामयो दोष विशेषेणानधिष्ठितः लिङ्गम् अव्यक्तमल्पत्वात् व्याधीनां तद्यथा यथम् तदेव व्यक्ततां यातं रूपम् इत्यभिधीयते संस्थानं व्यञ्जनं लिङ्गं लक्षणं चिह्नमाकृतिः हेतुव्याधिविपर्यस्त विपर्यस्तार्थकारिणाम् औषधान्न विहाराणाम् उपयोगं सुखावहं विद्यात् उपशयव्याधेः सहि सात्म्यमिति स्मृतः विपरीतोऽनुपशयो व्याध्याः सात्म्याभिसंज्ञितः यथा दुष्टेन दोषेण यथा चानुविसर्पता निवृत्तिर्रामयस्यास्य उपसम्प्राप्तिर्जातिरागतिः संख्याविकल्पप्राधान्य बलकालविशेषतः सा भिद्यते यथात्रैव वक्ष्यन्तेष्टौ ज्वरा इति दोषाणां समवेतानां विकल्पांशांशकल्पना स्वातन्त्र्यपारतन्त्राभ्यां व्याधेः प्राधान्यमादिशेत् हेत्वादिकार्ष्ण्यवयवैर्बलाबलविशेषणं नक्तन्दिनर्तुभुक्तांशैर्व्याधिकालो यथामलम् इति प्रोक्तो निदानार्थः तं व्यासेनोपदेक्षति सर्वेषामेव रोगाणां निदानं कुपितामलाः तत्प्रकोप्य स तु प्रोक्तं विविधाहितसेवनम् अहितो त्रिविधो योगस्त्रयाणां प्रागुतारुतः तिक्तोषणकषायाल्प वृक्षप्रमितभोजनैः धारणोदीरणनिशा जागरात्युच्चभाषणैः क्रियातियोगभीशोक चिन्ताव्यायाममैथुनैः ग्रीष्माहोरात्रिभुक्तान्ते प्रकुप्यते समीरणः पित्तं कट्वं लतीक्ष्णोष्ण पटुक्रोधविदाहिभिः शरन्मध्याह्नरात्र्यर्धविदाह समयेषु च स्वाध्वं ललवणस्निग्ध गुर्वभिष्यन्द्यशीतलैः आस्यास्वप्नसुखाजीर्ण दिवा स्वप्नातिबृहणैः प्रच्छर्दनाद्ययोगेन भुक्तमात्रवसन्तयोः पूर्वाह्णे पूर्वरात्रे च श्लेष्माद्वन्द्वतु सङ्करात् मिश्रीभावात् समस्तानां सन्निपातस्तथा पुनः सङ्कीर्णाजीर्णविषमविरुद्धाद्यशनादिभिः व्यापन्नमद्यपानीय शुष्कशाकाममूलकैः पिण्याकमृद्यवसुरापूतिशुष्ककृशामिषैः दोषत्रयकरैस्तैस्तैर्तथान्न परिवर्तनात् ऋतोर्दुष्टात् पुरोवातात् ग्रहावेशाद्विषाद्गरात् दुष्टान्नात् पर्वताश्लेषात् ग्रहैर्जन्मर्क्षपीडनात् मिथ्यायोगाच्च विविधात् पापानाञ्च निषेवणात् स्त्रीणां प्रसववैषम्यात् तथा मिथ्योपचारतः प्रतिरोगमिति क्रुद्धः रोगाधिष्ठानगामिनीः रसायनिः प्रपद्याशु दोषादेहे विकुर्वते इति निदानस्थाने प्रथमोऽध्यायः।